मेदिनि विश्वविनोदिनि नन्दिनुते गिरिवरविन्ध्यशिरोधिनि वासिनि विष्णुविलासिनि जिष्णुनुते भगवति हेशितिकण्ठकुटुम्बिनि भूरि कुटुम्बिनि भूरि कृते जय जय हे महिषासुरमर्दिनि रम्यकपर्दिनि शैलसुते। इदानीम् एतत् एतं श्लोकं वयं पठितवन्तः। अग्रिमश्लोकं वयं पश्यामः। अग्रिमश्लोकः अस्ति, अहम् एकवारं प्रथमं वदामि, प्रथमं तस्य उच्चारणं पठनीयम्, अनन्तरं वयम् अर्थं पश्यामः। सुरवरवर्षिणि दुर्धरधर्षिणि दुर्मुखमर्षिणि हर्षरते त्रिभुवनपोषिणि शङ्करतोषिणि किल्बिषमोषिणि घोषरते धनुजनिरोषिणि दिदिसुतरोषिणि दुर्मदशोषिणि सिन्धुसुते जय जय हे महिषासुरमर्दिनि रम्यकपर्दिनि शैलसुते। अत्र कुत्रचित् पुस्तके पाठभेदः अस्ति, विशिष्य किल्बिष इति तत्र कल्मष इति अस्ति कुत्रचित्। तत्र कोऽपि दोषः नास्ति, समानार्थः एव, भिन्नरीत्या वदन्ति, तावदेव अस्ति। इदानीम् एतस्य यदा प्रथमश्लोकस्य वयम् अन्वयरीत्या अर्थं दृष्टवन्तः, एवम् एतस्यापि श्लोकस्य वयं पश्यामः। सुरवरवर्षिणि दुर्धरधर्षिणि, पश्यतु, सुरवरवर्षिणि दुर्धरधर्षिणि दुर्मुखमर्षिणि हर्षरते त्रिभुवनपोषिणि शङ्करतोषिणि किल्बिषमोषिणि घोषरते धनुजनिरोषिणि दिदिसुतरोषिणि दुर्मदशोषिणि सिन्धुसुते। अत्र सुरवरवर्षिणि दुर्धरधर्षिणि इति अस्ति। सुरवरवर्षिणि, सुरः इत्युक्ते देवः इत्यर्थः। देवानां कृते सुरवरवर्षिणि, देवानां कृते वरवर्षणं करोति सा कीदृशी अस्ति इत्युक्ते भगवत्याः विषये वदति। भगवती कीदृशी अस्ति इत्युक्ते सुराणां कृते, देवानां कृते यत्र सुरचिन्तनमस्ति, यत्र देवचिन्तनमस्ति, तत्र वरवर्षणं करोति। देवचिन्तनम् इत्युक्ते कः अर्थः? उत्तमचिन्तनम् इत्यर्थः। सुरचिन्तनम् इत्युक्ते असुरचिन्तनं नास्ति। असुरः सुरः तयोः कः भेदः इति अस्माभिः चिन्तनीयम्। वयम् अग्रे आगच्छामः। तत्र सामान्य अर्थः अस्ति तस्य, सुराणां वरवर्षणं, सुरवरवर्षिणि, सुराणां कृते, देवानां कृते ये देवचिन्तनं करोति, ये उत्तमचिन्तनं करोति, ये भावात्मकजीवनं कुर्वन्ति, तेषां कृते वरवर्षणं करोति सा। द्वितीयं दुर्धरधर्षिणि। प्रथमश्लोकस्य एतस्य श्लोकस्य एकः भेदः अस्ति। प्रथमश्लोके सर्वमपि भावात्मकं पासिटिव् एव उक्तवान्। विश्वविनोदिनि नन्दिनुते गिरिवरविन्ध्यशिरोधिनिवासिनि विष्णुविलासिनि जिष्णुनुते भगवति हेशिति कण्ठकुटुम्बिनि भूरि कुटुम्बिनि भूरि कृते इति उक्तवन्तः। अत्र पश्यतु, एकं पासिटिव् वदति, एकं नेगेटिव् वदति। सुरवरवर्षिणि, देवचिन्तनं कः करोति, अथवा यत्र देवचिन्तनमस्ति, यस्मिन् ईश्वरीयचिन्तनमस्ति, तत्र सा किं करोति? सुरवरवर्षिणि, तत्र वरवर्षं करोति। समनन्तरं वदति दुर्धरधर्षिणि। यः दुर्धरः अस्ति, तस्य, दुर्धरः इत्युक्ते यत् न धरणीयं तद् धरति, तादृशः दुर्धरः अस्ति। इत्युक्ते
सुरः नास्ति, सः असुरः अस्ति इत्युक्ते दुःस्वभावयुक्तः। सः किं धरति, धरति इत्युक्ते तस्मिन् किम् अस्ति, तद् दुर्धरः सः। तस्य किं करोति, दुर्धरधर्षिणी, तद्वयमपि मिलित्वा उक्तवान्। इत्युक्ते देवानां कृते वरवर्षणं करोति, दुष्टानां दमनं करोति, दुष्टानां दर्शनं करोति, धर्षिणी। अनन्तरं दुर्मुखमर्षिणि हर्षरते। अनन्तरं सा कीदृशी अस्ति, दुर्मुखमर्षिणि। यः दुर्मुखः अस्ति, दुर्धरः, दुर्मुखः, एते सर्वे असुराः। सामान्यतया देवी भागवते एतेषां सर्वेषां नामानि सन्ति। इदानीम् एकैकस्य असुरस्य नाम कथनस्य आरम्भः जातः। एते असुराः कथारूपेण पश्यामः चेत् देवी भागवते वयं द्रष्टुं शक्नुमः, अथवा देवी महात्म्ये द्रष्टुं शक्नुमः। तत्र तेषां तादृशी कथा अस्ति। अनन्तरकथा, अनन्तरम् अस्माकम् अन्तरङ्गे अपि एतादृशजनाः भवन्ति। दुर्धरः, दुर्मुखः, किं द्वयम् इति वयम् अग्रे पश्यामः। दुर्मुखमर्षिणी अस्ति सा। अनन्तरं हर्षरते, हर्षे, यदा आनन्दः कुत्र अस्ति तत्र रतिः अस्ति, तत्र सा रतिः अनुभवति। आनन्दे हर्षे सा आनन्दम् अनुभवति, हर्षे सा रतिम् अनुभवति, हर्षे सा भवति इत्यर्थः। यत्र आनन्दः, सन्तोषः, हर्षः भवति तत्र का अस्ति, भगवती अपि अस्ति। यत्र यत्र वयं सन्तोषं पश्यामः, यत्र यत्र वयम् आनन्दं पश्यामः, तत्र भगवत्याः सान्निध्यम् अस्ति इति अस्माभिः अवगन्तव्यम्। इदानीं प्रथमपङ्क्तिद्वयं सुरवरवर्षिणी, दुर्धरधर्षिणी, दुर्मुखमर्षिणी हर्षरते। पश्यतु, सुरवरवर्षिणी, दुर्धरधर्षिणी, दुर्मुखमर्षिणी हर्षरते। एवमस्ति पङ्क्तिद्वयं। सामान्य अर्थं वयम् अवगतवन्तः। अग्रिमपङ्क्तिः अस्ति त्रिभुवनपोषिणी। त्रिभुवनं, भुवनत्रयस्य, भूलोकं, भुवर्लोकं, स्वर्लोकम् इति त्रिभुवनस्य अपि पोषणं करोति सा। सामान्यतया कति लोकाः सन्ति, उपरि 7 लोकाः सन्ति, अधः 7 लोकाः सन्ति, आहत्य 14 लोकाः सन्ति। वयं गायत्रीमन्त्रात् पूर्वं वयं वदामः ॐ भूः, ॐ भुवः, ॐ स्वः, ॐ महः, ॐ जनः, ॐ तपः, ॐ सत्यम्। एवं 7 लोकाः उपरि, भूर्भुव स्वः इति त्रिलोकमिति वदामः। 7 लोकमध्ये त्रिलोकं भूर्भुव स्वः, भूलोकं, भुवर्लोकं, स्वर्लोकम्। त्रिभुवनस्य अपि एवमेव अधः अपि लोकाः सन्ति। अतल वितल सुतल तलातल पाताल इति अधः, अधः 7, उपरि 7, आहत्य 14 लोकाः। तत्र त्रिभुवनस्य अपि, इत्युक्ते त्रिभुवनस्य प्राधान्यमस्ति इति कारणेन वदति, त्रिभुवनस्य अपि पोषणं करोति सा, का, भगवती। अनन्तरं कीदृशी अस्ति, शङ्करतोषिणी। पश्यतु कथं पदप्रयोगं करोति। शङ्करस्य आनन्दं जनयति सा। शङ्कराय आनन्दं दातव्यं चेत्, शङ्करे सन्तोषस्य जननं करणीयं चेत्, शङ्करस्य अपेक्षया, शिवस्य अपेक्षया अपि उपरि अस्ति तस्याः स्थितिः। इत्युक्ते भगवत्याः स्थानं वदति तत्र। शङ्करस्यापि तोषिणी अस्ति। शङ्करम् आनन्दं, शङ्कराय आनन्दं ददाति तादृशी। अनन्तरं किल्बिषमोषिणी। किल्बिषम् इत्युक्ते कलङ्कम् इत्यर्थः। कल्मषम् इति कुत्रचित् पाठभेदः दृश्यते। कल्मषम् इत्युक्ते तदेव कलङ्कः। तस्य मोषिणी, तत् नाशं करोति, तस्य मोषणं करोति। अनन्तरं किं वदति, घोषरते। सा घोषरते अस्ति। घोषरते, घोषमित्युक्ते कस्य, वेदशब्दानां घोषः इति वदति। यत्र वेद उच्चारणं भवति तत्र सा रतिम् अनुभवति। पूर्वं कुत्र रतिम् अनुभवति इति उक्तवन्तः, हर्षे। यत्र आनन्दः अस्ति तत्र सन्तोषः, तत् सत् स्वरूपमस्ति। अत्र किमस्ति, घोषरते, यत्र वेदोच्चारणमस्ति तत्र आनन्दः, चित् स्वरूपमस्ति। अनन्तरं वदति सिन्धुसुते इति अग्रे वदति, तत्र आनन्दं, सत् चित् आनन्दं, 3 स्थानेषु अपि भगवती अस्ति इति 3 पदानि, हर्षरते, घोषरते, सिन्धुसुते इति उपयोगं करोति। पश्यतु, त्रिभुवनपोषिणी, शङ्करतोषिणी,
किल्बिषमोषिणि घोषरते अनन्तरं धनुजनिरोषिणि दिदिसुतरोषिणि दुर्मदशोषिणि सिन्धुसुते कीदृशी अस्ति अनन्तरं धनुजः धनुजः इत्युक्ते असुरः इत्यर्थः दानवः इत्यर्थः धनुज निरोषिणि तस्य निरोषणं करोति तस्य निरोधं करोति सा अनन्तरं दिदिसुत रोषिणि दानवः दैत्यः इति द्विविध असुराः सन्ति तत्र दैत्यानामपि दानवानां दैत्यानां दिदिसुतः दैत्याः तेषां रोषणं तेषाम् उपरि क्रोधं करोति इत्युक्ते तानपि समापयति अनन्तरं दुर्मदशोषिणि यत्र दुर्मदमस्ति अन्येकः असुरः मदः अहङ्कारः दुर्मदः कुत्र अस्ति तस्य शोषणं करोति तादृशी सा कीदृशी अस्ति सिन्धुसुते सा कुत्र अस्ति सिन्धु इत्युक्ते समुद्रः इत्यर्थः एकः अर्थः किं वदामः दुग्धसमुद्रमस्ति किल दुग्धसमुद्रे का आसीत् लक्ष्मीदेवी लक्ष्मीदेवीम् आह्वयति लक्ष्मीदेव्याः इति सिन्धुसुते इति आह्वयति लक्ष्मी भगवती ऐश्वर्यस्य देवताम् आह्वयति अनन्तरं वदति जय जय हे महिषासुरमर्दिनि रम्यकपर्दिनि शैलसुते एतत् एतस्य सामान्य अर्थः अस्ति इदानीं प्रतिपदस्य अर्थं वयम् अवगतवन्तः इति अहं चिन्तयामि सुरवरवर्षिणि इत्युक्ते देवानां कृते सुरवरवर्षिणि देवानां कृते किं करोति सा वरवर्षं ददाति दुर्धरधर्षिणि ये दुर्धराः सन्ति तेषां किं वदामि तेषां धर्षिणि इत्युक्ते तान् अधः स्थापयन्ति तान् निरोधयन्ति दुर्मुखमर्षिणि ये दुर्मुखः अस्ति तस्य अमर्षं करोति अनन्तरं हर्षरते तादृशी सा हर्षरते यत्र आनन्दः अस्ति तत्र तिष्ठति द्वितीयं त्रिभुवनपोषिणि शङ्करतोषिणि त्रिभुवनस्य अपि पोषणं करोति अनन्तरं शङ्करस्य आनन्दं ददाति किल्बिषमोषिणि दुःखस्य अथवा कलङ्कस्य मोषणं करोति इत्युक्ते ततः निराकरोति घोषरते वेदघोषः कुत्र अस्ति तत्र रते तत्र रतिमनुभवति वेदघोषे तादृशी भगवती अनन्तरं धनुजनिरोषिणि दानवानां दिदिसुतशोषिणि दिदिसुतरोषिणि इत्युक्ते दैत्यानां द्विविध असुराः तेषां दुर्मदशोषिणि ये दुर्मदाः सन्ति तेषां शोषणं करोति तादृशलक्ष्मी इत्यर्थः एतत् एतस्य सामान्य अर्थः अस्ति एतस्य कः एकैकपदं स्वीकृत्य वयं चिन्तयितुं शक्नुमः पश्यतु सुरवरवर्षिणि इति अस्ति सुरवरः इत्युक्ते देवः इत्यर्थः यः देवः अस्ति तस्य कृते भगवती किं करोति वरवर्षं करोति इत्युक्ते कः अर्थः अनुग्रहं करोति कः सुरः इत्युक्ते देवः इत्युक्ते कः देवः असुरः इति तद् भावद्वयमस्ति किल अस्माकम् अन्तरङ्गे एव अस्ति देवाः अस्माकम् अन्तरङ्गे एव अस्ति असुराः देवाः अपि असुराः अपि अस्माकम् अन्तरङ्गे अस्ति इत्युक्ते कः अर्थः अस्माकम् अन्तरङ्गे देवाः असुराः अस्ति इत्युक्ते सद्गुणः अथवा दुर्गुणः सद्गुणः इत्युक्ते असुरः इत्यस्य अर्थं वयं पूर्वम् एकवारं दृष्टवन्तः असु मध्ये रमति इति असुरः असु इत्युक्ते कः अर्थः इन्द्रिय इत्यर्थः असु इत्युक्ते इन्द्रियः इत्यर्थः यः इन्द्रियेषु रमति अथवा यः इन्द्रिये आनन्दं पश्यति इन्द्रियेषु एव जीवनं करोति सः असुरः अस्माभिः चिन्तनीयं वयं स्वयं सुराः वा असुराः वा वयम् अस्माकम् इन्द्रियाणां पृष्ठतः गच्छामः चेत् इन्द्रियेषु एव अस्माकं रतिः अस्ति चेत् इन्द्रियेषु एव वयम् आनन्दम् अनुभवामः चेत् वयम् अपि असुराः इति भवामः स्वाभाविकतया वयम् असुराणां चित्राणि यदा पश्यामः पश्यतु ये चित्रलेखनं कुर्वन्ति तेषां
लेखनस्य सामर्थ्यं ते तत् चित्रे आनयन्ति किल असुराणां चित्रं पश्यतु दीर्घा जिह्वा भवति सर्वदा असुराणां चित्रं बृहत् नेत्रं भवति नेत्रद्वयं बहु बृहत् भवति कर्णद्वयमपि बहु बृहत् भवति जिह्वा बहिः आगच्छति दन्ताः बहिरागच्छन्ति एवं पश्यामः सर्व इन्द्रियाणि बृहत् बृहत् इति सूचयति सर्व इन्द्रियाणि बृहत् बृहत् अस्ति इत्युक्ते इन्द्रियेषु एव तस्य रतिः अस्ति किन्तु यः देवः अस्ति यः सुरः अस्ति सः तस्य अन्तरङ्गे आनन्दम् अनुभवति सः आनन्दार्थं बहिः न पश्यति इन्द्रियद्वारा यः आनन्दं पश्यति सः किं करोति इन्द्रियद्वारा इन्द्रियविषयं प्रति गच्छति किल अनन्तरं तत्र आनन्दम् अनुभवति विषयः तु बहिः अस्ति यः बहिः पश्यति सः एव असुरः किन्तु यः सर्वस्यापि कारणं यः बहिः अन्वेषणं करोति यः बहिः पश्यति सः असुरचिन्तकः अस्ति किन्तु यः सर्वमपि अन्तरङ्गे पश्यति सर्वमपि स्वस्मिन् पश्यति सर्वमपि आत्मनि पश्यति सः सुरः अस्ति यः स्वस्य अन्तरङ्गं पश्यन् अथवा आत्मावलोकनं कुर्वन् जीवने आत्मीयजीवनं करोति तस्य अनुग्रहवर्षं करोति सा का भगवती इत्यर्थः यः ध्यानं करोति सामान्य अर्थं वदामः चेत् यः ध्यानं करोति अथवा यः श्रद्धया जीवनं करोति श्रद्धा ध्यानं जप पूजा एतादृश सर्वाणि कार्याणि वयं किं कुर्मः अन्तरङ्गं प्रति पश्यामः स्वस्य अन्तरङ्गं प्रति द्रष्टुमेव एतत् सर्वं यत्किमपि कार्यं स्वीकरोतु वयं सामान्यतया अत्यन्तप्रथमस्तरे अस्ति पूजा वयं पूजां कुर्मः पूजाद्वारा वयं किं कुर्मः यः पूजां करोति सः किं करोति वस्तुतया तस्य पञ्चभूतात्मकशरीरं जल गन्ध पुष्प धूप दीप इत्युक्ते पृथिवी अप् तेजस् वायु आकाश एतत् उपयुज्य एव एतस्य शरीरस्य निर्माणं कृतमस्ति पार्थिवांशमस्ति पृथिवी अप् जलांशमस्ति तेजस् अस्ति वायुः अस्ति आकाशः अस्ति एतस्य स्वरूपम् अस्ति पूजार्थं वयं पञ्चवस्तूनाम् उपयोगं कुर्मः किं जलं गन्धं पुष्पं धूपं दीपं दीपः जलं कस्य जलम् अप् जलमेव गन्धः कस्य पृथिवी अस्माभिः तर्कशास्त्रस्य अध्ययनं करणीयं तर्कशास्त्रे उक्तमस्ति पृथिवीगुणं गन्धवती पृथिवी इति तत्र उक्तमस्ति पृथिवी इति कथम् अवगच्छति गन्धमस्ति गन्धयुक्ता अस्ति इति कारणेन पृथिवी सा अस्य सर्वं कारणं वयम् इदानीं विवरणं कर्तुं न शक्नुमः अग्रे अग्रे गच्छति एकवारं तर्कसङ्ग्रहं पुस्तकं न्यूनातिन्यूनं स्वीकृत्य पश्यतु तत्र एकैकस्यापि जलम् इत्युक्ते किं पृथिवी इत्युक्ते किं किमर्थं पृथिवी गुणः कः जलस्य गुणः कः तेजः इति वयं वदामः तस्य गुणः कः उष्णं प्रकाशः किल एतद्वयमेव तेजः तदेव पश्यतु तत्र तत् पूजायां वयं किं प्रदर्शयामः दीपं प्रदर्शयामः पृथिवी अप् तेजस् तेजस्थाने दीपः वायुस्थाने पुष्पम् वम् आकाशात्मने पुष्पं कल्पयामि इति अस्ति वम् इति तस्य बीजम् अनन्तरम् आकाश तस्य स्थानं कस्य शब्दः कुत्र भवति आकाशे आकाशः नास्ति चेत् स्पेस् नास्ति चेत् शब्दः एव नास्ति इदानीम् अहं वदामि भवन्तः शृण्वन्ति अथवा मम समीपे उपविशन्ति ते शृण्वन्ति तस्य कारणं किम् अत्र आकाशः अस्ति किल आकाशः नास्ति चेत् शब्दस्य स्थानमेव नास्ति अस्माकं कर्णे अपि आकाशः अस्ति भिन्नविषयः अस्ति किमर्थम् उक्तवान् तादृश पञ्च इन्द्रियाणि अस्माकं पञ्चवस्तूनां पञ्च इन्द्रियाणि न पञ्चवस्तूनि पञ्चभूतानि उपयुज्य अस्माकं शरीरस्य निर्माणं कृतवन्तः तानि वस्तूनि वयम् एकैकवस्तुरूपेण जलं
गन्धं पुष्प धूप दीप एतादृशवस्तुरूपेण वयम् ईश्वरस्य सूक्ष्मशरीरे वयं समर्पणं कुर्मः। तत्र किमस्ति ईश्वरे? ईश्वरस्य विग्रहं वयं स्थापयामः, तत्रापि यदि पञ्चवस्तूनि एव। कथं वयं मयि विद्यमान ईश्वरचैतन्यम् अहम् एकविग्रहे कथं पश्यामि? उपाधिका एतानि एव पञ्चवस्तूनि। तदर्थं किं करणीयं? ध्यानेन सङ्कल्पेन, किल सङ्कल्प एव तत्र अत्यन्तप्रधानमस्ति। या कापि पूजा भवतु सङ्कल्पं विना न भवति एव। प्रथममेव सङ्कल्पं करोति। सङ्कल्पं कुत्र करोति? मनसि, अन्तरङ्गे। अन्तरङ्गं प्रति गमनस्य आरम्भः एव पूजा। ध्यानं तत्र वक्तव्यमेव नास्ति, ध्यानम् इत्युक्ते तदेव। एवं यः स्तोत्रादिपारायणद्वारा अथवा पूजादिकरणद्वारा अथवा ध्यानश्रद्धादि अनुष्ठानद्वारा यः स्वस्य अन्तरङ्गं प्रति यात्रां करोति सः एव कः? सुरः। यः विषयद्वारा इन्द्रियाणां द्वारा बहिः विद्यमानविषयेषु रतिम् अनुभवति सः तत्र रति इत्युक्ते तत्र आनन्दम् अनुभवति। आनन्दः इति वक्तुं न शक्यते। तत्र सः आनन्दम् इति चिन्तयति, सः कः? असुरः। देवचैतन्यम् ईश्वरचैतन्यं कुत्र भवति? कुत्र तस्य प्रसादः भवति? यः ध्यानं करोति तस्मिन्। तदेव सुरवरवर्षिणी इति उक्तम्। वरवर्षं करोति इत्युक्ते वरं वर्षं करोति। प्रतिपदं पश्यतु। वर्षं करोति इत्युक्ते कः अर्थः? 1 2 3 4 इति ददाति न। गत्वा अस्माभिः प्रष्टव्यं नास्ति। यदा वयं मन्दिरं गत्वा पृच्छामः मम तदावश्यकम् एतदावश्यकम् इति लिस्ट् दातव्यं नास्ति। यस्मिन् सन्दर्भे अन्तरङ्गे सुरचिन्तनम् आगच्छति तस्मिन् सन्दर्भे वरवर्षः भवति। तादृशजनाः सन्ति किल? वयं जीवने अपि कदाचित् तादृशजनान् वयं द्रष्टुं शक्नुमः। केचन जनैः सह वयं मिलामः अथवा केचन जनैः सह वयं गच्छामः, सर्वाणि कार्याणि मिलन्ति। कदाचित् वयं न अवगच्छामः एव। कारणं किम्? अवगन्तव्यं तत्र ईश्वरचैतन्यम् अस्ति। तदेव अस्मिन् स्तोत्रे वदति। वृथा तत् न सम्भवति। तस्मिन् देवगुणः अस्ति, तस्मिन् सुरचिन्तनमस्ति, तस्मिन् सत्त्वगुणमस्ति। तादृशजनाः कुत्र कुत्र गच्छन्ति सर्वत्र विजयः भवति, सर्वत्र आनन्दः भवति, सर्वत्र सन्तोषः भवति। तस्य सान्निध्यमात्रेण परिसरे सर्वत्र शान्तिः आगच्छति। तदेव सुरवरवर्षिणी इति वदति। अनन्तरं दुर्धरधर्षिणी, विपरीतं यदुक्तं तस्य विपरीतम्। इदानीं विपरीतम् इत्युक्ते भागद्वयम् एवमेव प्रदर्शयति। एकं पासिटिव् भावात्मकचिन्तनं प्रदर्शयति, असुरात्मकचिन्तनं प्रदर्शयति। इत्युक्ते दुर्धरधर्षिणी अस्ति सा। दुर्धरधर्षिणी इत्युक्ते कः अर्थः? यं कमपि वयम् एकस्मिन् स्थाने उपावेशयामः इति चिन्तयतु। एकस्थाने एकम् उपावेशयामः, तस्य कृते तद् स्थानं मिलति इति कारणेन अन्येषां सर्वेषां सः कष्टं जनयति चेत् सः दुर्धरः अस्ति। इत्युक्ते तादृशजनाः सन्ति किल? बहवः केचन जनाः सन्ति। तम् एकस्थाने उपवेशयामः चेत् तस्य स्थानस्य सः दुरुपयोगं करोति। सः धरति, तद् स्थानं धरति। कदा दुर्धरः कथं धरति? दुरीत्या धरति। दुरीत्या धरति इत्युक्ते दुरुपयोगं करोति सः स्थानस्य। यः कोऽपि एकः अस्माभिः तस्मात् ततः किं चिन्तनीयं? यस्य कस्यापि कृते ईश्वरानुग्रहेण यत्किमपि स्थानं मिलति चेत् तस्य स्थानस्य सदुपयोगः करणीयः। अहं तस्मिन् स्थाने उपविशामि इति कारणेन 10 जनानाम् अन्तरङ्गे अहं दुःखं जनयामि चेत् अहं कः अस्मि? दुर्धरः अस्मि, अहम् असुरः अस्मि। किन्तु अहं तस्मिन् स्थाने, एतत् सर्वेषां भवति। केचन जनाः पितुः स्थाने उपविशन्ति। पितुः स्थाने उपवेष्टुं योग्यः वा न वा इति स्वयं चिन्तनीयम्।
केचन जनाः मातुः स्थाने उपविशन्ति, काश्चन मातरः काश्चन भगिन्यः माता भवन्ति। अहं मातृस्थाने उपवेष्टुं योग्या अस्ति वा इति चिन्तनीयं। माता अस्ति चेत् तदस्ति, माता अस्ति चेत् एतदस्ति, एवं सर्वं वयं वदामः। अथवा महिला चेत् महिलायाः स्थानमस्ति, तत्र महिला उपविशति इति कारणेन तस्मिन् कुटुम्बे सर्वत्र ऐश्वर्यं भवेत् किल, तदा एव सा दुर्धरा नास्ति। अथवा अन्यथा चेत् दुर्धरा अस्ति। यत्र दुर्धरा भवति तत्र भगवती किं भवति, ईश्वरसान्निध्यं न भवति, तत्र एक विरोधशक्तिः भवति, तत्र दुर्धरधर्षिणी अस्ति सा। तादृशकार्याणि मन्दं मन्दम् अपनयति सा, ततः दूरं नयति। पुनः किं वदति, दुर्धरः अनन्तरं दुर्मुखः। सर्वे असुराः एव। दुर्मुखः इत्युक्ते कः अर्थः, मुखम् इति संस्कृते भिन्नभिन्न अर्थमस्ति। मुखम् इत्युक्ते वदनम् इत्यपि एकः अर्थः अस्ति, मुखम् इत्युक्ते अस्माकं मौत् इत्यपि अर्थः अस्ति, मुखम् इत्युक्ते जिह्वा इत्यपि अर्थः अस्ति। आयुर्वेदे जिह्वारोगः इत्युक्ते मुखरोगः इत्येव वदन्ति, तस्य जिह्वा इत्युक्ते मुखम् इत्येव अर्थः। इत्युक्ते अत्र दुर्मुखम् इत्युक्ते तत्र किं वदति, सामान्यतया वयं वक्तुं शक्नुमः। दुर्मुख इत्युक्ते कः असुरः, सः दुष्टवाक् यः उच्चरति सः। मुखात् कीदृशानि पदानि आगच्छन्ति तद् तम् असुरमपि करोति, सुरमपि करोति किल। केचन जनानां मुखतः सर्वदा वेदं स्वीकृत्य पठन्तु, तत्र का प्रार्थना आगच्छति, सर्वे भवन्तु सुखिनः किल, सर्वे सुखमनुभवन्तु इत्येव। सर्वे सन्तु निरामया, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्, अथवा लोकाः समस्ताः सुखिनो भवन्तु, अथवा कृण्वन्तो विश्वमार्यं, यत्किमपि पश्यतु, ओम शान्ति शान्ति शान्तिः, यत्किमपि सूक्तं स्वीकृत्य पश्यतु, सर्वत्र किमस्ति, दुर्मुखः नास्ति। किन्तु कुत्रचित् उत्तमसन्दर्भे अपि केचन जनाः सन्ति असमीचीनसम्भाषणं करोति। तेषां मुखतः सन्तोषस्य सन्दर्भे अपि आनन्दस्य सन्दर्भे अपि किम् आगच्छति, असमीचीनवाक् आगच्छति। तस्य कः अर्थः, वाक् इत्यस्य अतीव शक्तिः अस्ति। अत्रैव भाषायाः स्थानम्, अहं तस्मिन् विषये यदा कदापि वदामि इति चिन्तितवान्। भाषायाः मुख्यत्वं तत्र अस्ति। किमर्थं मातृभाषा अथवा किमर्थं संस्कृतभाषा, किमर्थं वयम् अन्य एतादृश अस्माकं संस्कारात् निष्पन्ना भाषा, संस्कारद्वारा आर्जिता भाषा किमर्थम् अस्माभिः अध्येतव्या। पश्यतु, वयम् अस्माकं मातृभाषाद्वारा एकं कार्यम् अवगच्छामः, तस्य विकारमेव वयम् अवगच्छामः, वैकारिकभावः वयम् अवगच्छामः। सत्यं, लोके सर्वविधसृष्टि वैकारिकभावेन करोति वा वैचारिकभावेन करोति वा, वैकारिकभावेन। वैचारिकभावेन किमपि न भविष्यति। विचारतः सृष्टि न किल, विकारतः सृष्टि, विकारम् अपि विद्या एव। किन्तु वैकारिकता कुत्र अस्ति, वयं सामान्यतया अवगन्तुं शक्नुमः। अस्माकं प्रदेशेषु एकैकः स्वस्य स्वस्य ग्रामभाषां चिन्तयतु किल। ग्रामभाषायाः ग्रामीणभाषायाः वयं यत् कोलोकियल् लाङ्ग्वेज् इति वदामः, तस्य जीवः अस्ति किल। तस्य जीवः टेक्स्ट् बुक् भाषायाः नास्ति। यद् टेक्स्ट् बुक् मध्ये भवति, यद् ग्रन्थे भवति, सा भाषा ग्रन्थमयी अस्ति। ग्रन्थमयी भाषा न जीवति। किन्तु भाषा कुत्र जीवति, वाक् मुखे किल। यः वदति तत्र, शिशुः वदति तत्रापि जीवति। तस्मादेव वयं
वयं परम्परया सहस्रवर्षेभ्यः अस्माकं पिता पितामहः प्रपितामहः प्रप्रपितामहः एवम् अस्माकं यत् वयं वदामः किल अहम् एतस्मिन् कुले अस्मि अथवा एतस्यां परम्परायाम् अस्ति एतस्याः परम्परायाः ऋषि भारद्वाज ऋषि मम गोत्रम् इति वदामः तस्य गोत्रस्य एका भाषा अस्ति तस्याः परम्परायाः एका भाषा अस्ति अस्माकं जीवनवातावरणस्य एका भाषा अस्ति सा भाषा जीवन्ती अस्ति सा भाषा एव जीवति तया भाषया एव अस्माभिः कार्याणि सम्यक् अवगन्तुं शक्यते इत्युक्ते कः अर्थः तया भाषया एव अहं मां प्रकटयितुं शक्नोमि सत्यं मम अन्तरङ्गे विद्यमान अस्मिता इत्युक्ते अहमस्मि इति भावः खलु मम सः भावः तस्य भावस्य अभिव्यञ्जनं करणीयम् अभिव्यञ्जनम् इत्युक्ते तस्य प्रकटीकरणं तस्य एक्स्प्रेशन् करणीयं मया तस्य प्रकटीकरणाय अहम् उपयोगं करोमि लाङ्ग्वेज् सत्यं किमर्थं लाङ्ग्वेज् उपयोगः कः भाषायाः उपयोगः कः अस्माकम् अन्तरङ्गे विद्यमानसत्त्वस्य अस्माकम् अन्तरङ्गे विद्यमानभावस्य प्रकटीकरणं तस्य प्रकटीकरणम् अहं सम्यक् कर्तुं शक्नोमि मम मातृभाषया मम संस्कृतेः भाषया मम परम्परायाः भाषया तत्र पदानि एव नावश्यकानि सर्वाणि पदानि कदाचित् भवन्तः पश्यन्ति प्रतिपदस्य अर्थः वयं यदा पश्यामः डिक्षनरी मध्ये एकं मीनिङ्ग् भवति डिक्षनरी मीनिङ्ग् न तस्य मीनिङ्ग् वस्तुतः डिक्षनरी मीनिङ्ग् मृतमेव उदाहरणार्थं कायं शरीरम् इत्यस्य वयं वदामः पर्यायः इत्युक्ते सिनोनिमस् भिन्नभिन्नपदानि इति वयं वदामः किल पर्यायपदानि शरीरम् इत्यस्य पर्यायपदमस्ति कायः इत्युक्ते कः अर्थः कथम् आगच्छति तद् सृष्टं भवति इति कारणेन एव जीवति इति कारणेन एव सत्यम् एतस्य शरीरस्य कायः इति नाम अथवा क्षेत्रम् इति नाम किमर्थम् अभवत् क्षेत्रमिति नाम किं केन कारणेन अस्ति अस्मिन् अन्यकार्याणि जनयितुं वयं शक्नुमः तेन कारणेन क्षेत्रमिति नाम अभवत् सत्यं तत्र वयं कायः इति पश्यामः चेत् तस्य ततः जन्म प्राप्नोति इति कारणेन काय इति भवति शरीरस्य अन्य एकपदं स्वीकरोतु मरणं भवति इति कारणेन शरीरम् इति वदति चीर्यते किल चीर्यते अनेन शरीरम् इति तत्र चीर्यते इति कः अर्थः नाशः भवति इत्यर्थः कायः इति स्थाने कः अर्थः वर्धनं भवति जन्म भवति इत्यर्थः एतत् पर्यायपदं वा अथवा विपरीतपदं वा समानपदस्य एव अर्थः एकस्मिन् स्थाने वदति जन्म प्राप्नोति इति कारणेन अथवा ततः उद्भवति ततः सम्भवति इति कारणेन अन्यस्थाने भवति नाशः भवति इति कारणेन एतत् द्वयमपि वयं डिक्षनरी स्वीकृत्य पश्यामः चेत् समानस्थाने लिखितमस्ति किल तद् एव वदामि तत् डिक्षनरी मीनिङ्ग् भिन्नं कस्मिन् सन्दर्भे शरीरस्य कायः इति उपयोगं करोति कस्मिन् सन्दर्भे शरीरस्य वयं शरीरमिति उपयोगं करोति कस्मिन् सन्दर्भे क्षेत्रमिति उपयोगं करोति भिन्नभिन्नसन्दर्भे भिन्नभिन्नपदानि वदामः किल कदाचित् किं कानिचन पदानि एव वयं न वदामः एकशब्दः पर्याप्तम् इति वदामः चेत् पर्याप्तं सत्यं ततः एकः अर्थः आगच्छति अस्तु इति कदाचित् अर्थः आगच्छति मास्तु इति कदाचित् अर्थः आगच्छति एतत् सर्वं डिक्षनरी मध्ये द्रष्टुं शक्नोमि वा न एतत् सर्वं कुतः आगच्छति एतादृश अक्षरः भवतु
शब्दः भवतु, पदं भवतु, वर्णः भवतु, वाक् भवतु, वाक्यानि भवतु, तस्य अर्थः कुतः आगच्छति? वास्तविकतया तस्य अर्थः कुतः आगच्छति? प्रयोगात्, अन्तरङ्गात्। सत्यं? यदा अहं वाक् उपयोगं करोमि, यदा अहं वदामि, तस्मिन् समये एव तस्य अर्थः आगच्छति। तत् डिक्षनरी मीनिङ्ग् कदापि नास्ति। तत् कुतः आगच्छति? किञ्चित् वा तस्य अवगमनं कुतः भवति? भावनातः भवति। अस्माकं भावनायामेव तस्य अर्थः अस्ति। तत्रैव एतस्य स्तोत्रस्य प्राधान्यमस्ति। स्तोत्रकृति इत्युक्ते शङ्कराचार्यः, माध्वाचार्यः, अनन्तरं रामानुजाचार्यः, ये ये महापुरुषाः आसन्, रमणमहर्षिः अथवा कमपि स्वीकरोतु, ते सर्वेपि स्तोत्राणि लिखितवन्तः। किमर्थं ते सर्वे स्तोत्राणि लिखितवन्तः? सामान्यस्तोत्राणि, अत्यन्तसरलता। एतत् स्तोत्रं पश्यतु कियत् सरलमस्ति। अथवा यस्य कस्यापि शङ्कराचार्यस्य किमपि तद् स्तोत्रं पश्य, किं निर्वाणषट्कं, मनोबुद्ध्यहङ्कारचित्तानि नाहं न च श्रोत्रजिह्वे न च घ्राणनेत्रे न च व्योमभूमिर्न तेजो न वायु चिदानन्दरूप शिवोऽहं शिवोऽहं। कथं वदति इति पश्यतु, अन्तरङ्गतः वदति सः किल। अथवा भवान्यष्टकं स्वीकरोतु, न जानामि पूजां न जानामि मन्त्रं न जानामि तन्त्रं न च न्यासयोगं, किमपि अहं न जानामि। कथं वदति सः? अन्तरङ्गात् तद् आगच्छति। अत्र न जानामि इत्यस्य कः अर्थः? ऐ डोण्ट् नो इत्यर्थः वा? न जानामि मन्त्रान् न जानामि, तस्य सर्वं वयं कदापि जीवने ट्रान्स्लेशन् कर्तुं न शक्नुमः। ट्रान्स्लेशन् केवलं न, तस्य अर्थः डिक्षनरी मीनिङ्ग् नास्ति इति अहं वदन्नस्मि। इत्युक्ते संस्कृत डिक्षनरी मध्ये अपि यद् लिखितं तदपि न, संस्कृत डिक्षनरी इति पूर्वं न आसीत्। तस्मात् तत्र लिखित अर्थः न, तस्य अर्थः कुतः आगच्छति? दुर्मुख इति कुतः अर्थः आगच्छति? तस्य मुखात् यदा निस्सरति पदानि, तत् एकशब्दः भवतु, एकवर्णः भवतु, एकपदं भवतु, एकवाक्यं भवतु, सर्वमपि कदाचित् नूतनं किमपि स्रष्टुं शक्नोति, कदाचित् सर्वस्य नाशमपि भवति किल। समानं दृश्यं वाल्मीकिः यदा दृष्टवान्, सः किं कृतवान्? रामायणस्य लेखनं कृतवान्। लोके प्रप्रथमवारं काव्यम् इति एकं सृष्टमभवत् किल। तत्र वदति, मा निषादप्रतिष्ठां त्वमगम शाश्वती सम यत् क्रौञ्चमिथुनादेकमवधिः काममोहितम्। यदा एकपक्षी अधः पतितम्, अन्यपक्षी शाखायाम् उपविश्य रोदनं करोति इति वाल्मीकिः यदा दृष्टवान्, वाल्मीकेः मनसि एवं चिन्तनं न अभवत्। तत्र तस्य गत्वा तस्य शरीरं स्वीकृत्य अहं मांसम् अहं खादामि इति न चिन्तितवान्। वेटः तदेव चिन्तितवान् किल। यः अस्त्रप्रयोगं कृतवान्, मारितवान्, सः वेटः किं कृतवान्? मारितवान्। यत्र स्वार्थचिन्तनमस्ति तत्र हननशक्तिः भवति, यत्र निस्वार्थचिन्तनमस्ति तत्र सृष्टिः भवति। तदेव अस्माभिः अत्र द्रष्टव्यं। तदेव द्वयमपि तत्र एवमेव अवतरयति। सुरवरवर्षिणि, अनन्तरं वदति दुर्धरधर्षिणि। एतद् द्वयमपि मिलित्वा किमर्थं नयति? द्विविधशक्तिः, अस्माकम् अन्तरङ्गे विद्यमान द्विविधशक्तिः। सुरवरवर्षिणि, अनन्तरं दुर्धरधर्षिणि, दुर्मुखमर्षिणि। दुर्मुखस्य किं करणीयं? यदा तादृश असुरः मयि सम्भवति, इत्युक्ते मयि तादृश आसुरिकप्रवृत्तिः आगच्छति, अमर्षणं करोतु। इत्युक्ते किं करोतु इति वदति? किं करणीयं? मम कोपः आगतः, मम मुखे कानिचन पदानि आगतानि। कीदृशानि पदानि वयं जानीमः, वयं गृहे उपयोगं कुर्मः कदाचित्। न करणीयानि तादृशानि पदानि यदा मुखे आगच्छति बहिः न त्यजतु। तदेव मर्षिणि इति। प्रतिपदम् अतिसुन्दरमस्ति। एतत् सर्वं व्याकरणं पठित्वा एवं दृष्ट्वा न लिखति न, तस्य अन्तरङ्गात् उद्भवति।
दुर्धर दुर्मुखं मर्षिणि दुर्मुखस्य किं करणीयं मर्षणं करणीयं मर्षणं करणीयम् इत्युक्ते किं यदा मुखे आगतं भवान् भवतः वैखरीरूपेण न त्यजतु एतत् शब्दलोके अत्यन्त उत्तमशास्त्रमस्ति एतत् स्तोत्रं सामान्यमिति न चिन्तनीयम् अस्माभिः किम् इत्युक्ते यदा शब्दः भवति मयि शब्दः भवति 4 रूपाणि भवन्ति तस्य यदा मम चिन्तने यत्किमपि अहं मयि असुरचिन्तनस्य आरम्भः यदा अभवत् कुत्र तस्य आरम्भः किमपि अहं न इच्छामि इति किमपि अहं पश्यामि मम अन्तरङ्गे मम परा इति स्थाने शब्दस्य परावस्थायां तद् निश्चलमस्ति तद् शब्दब्रह्म अस्ति ओम् इति अस्ति तत्र शान्तमस्ति तत्र अन्यत् किमपि प्रकम्पनं नास्ति तस्मिन् मम एकभावकारणेन दर्शनेन वा श्रवणेन वा केनापि कारणेन मयि एकः भावः उत्पन्नः तस्य भावकारणेन मम परा किम् अभवत् मन्दं परायाम् एकं चलनम् अभवत् परा वायु अग्नि मध्ये मन्दं संयोगं करोति वायु अग्नि संयोगं करोति इत्युक्ते सङ्गीतं ये जानन्ति ते जानन्ति कथं ते गायन्ति सङ्गीतशास्त्रे वदति शब्दस्य उत्पत्तिः स्वर उत्पत्तिः कुतः अस्माकं मूलाधारतः नाभिप्रदेशतः यदा शब्दस्य उत्पत्तिः भवति इदानीम् ओं ह्रं ह्रीं किमपि वयं यदा उच्चारणं कुर्मः तदा अन्तरङ्गता आ इति इतः आगच्छति किन्तु तस्य आगमनं कुतः परास्थितिमध्ये एकलघु चलनेन किं भवति तद् वायुः भवति अग्निः भवति प्रथमं वायुः अधिकं न भवति केवलम् अग्निः एव भवति अग्निः इत्युक्ते कः अर्थः फैर् इति न तद् द्वितीय डिक्षनरी पदं न तद् अग्निः इत्युक्ते कामाग्निः जठराग्निः सर्व इच्छाः अग्नेः अस्माकम् अन्तरङ्गे विद्यमान सर्वविध इच्छाः एकैक अग्निः अस्ति एकैक विचारः स अग्निः यदा अग्ने उत्पादनं यदा भवति तस्मिन् समये तत् परातः पश्यन्ती आगच्छति पश्यन्तीतः मध्यमां प्रति यदा गच्छति एतत् सर्वं 1 सेकेण्ड् मध्ये भविष्यति तत्र पश्यन्तीतः मध्यमां प्रति यदा तस्य परिवर्तनं भवति तदा विचारेण सह वायुः अपि योजयति सत्यं प्रथमं किमपि न आसीत् किम् इति वयं वक्तुं न शक्नुमः परब्रह्मस्वरूपी आसीत् शब्दब्रह्म आसीत् तत्र एकः विचारः आगतः सः विचारः अग्निः अभवत् किल सः अग्निः यदा तद् अग्निः चलति चलनार्थं किम् आवश्यकं वायुः आवश्यकं वायुः अग्निः द्वयं मिलति चेत् किं भवति परा पश्यन्ति मध्यमपर्यन्तम् आगतं मध्यमपर्यन्तम् अस्माकं नियन्त्रणे अस्ति तदा एव अत्र वदति दुर्मुखः न भवतु यदा मध्यमपर्यन्तम् आगच्छति सः दुर्मुखः न भविष्यति कदा सः दुर्मुखः भविष्यति वैखरी तस्य आगच्छति वैखरी इत्युक्ते वयं यदा व्याकरणशास्त्रे पठामः अकुह विसर्जनीयानां कण्ठः उपूपद्मानीयानाम् ओष्ठापर्यन्तं किल अकुह विसर्जनीय आ अकारं कवर्गतः पकारं म पर्यन्तम् इत्युक्ते आ तः म पर्यन्तं तस्मादेव वयम् ओं मध्ये आ उ म इति वदामः आ इति प्रथमाक्षरं म इति अन्तिमाक्षरं मनुष्येण उच्चारणं कर्तुं शक्यते इति प्रथमाक्षरमस्ति किम् आ स्वतन्त्रतया उच्चार्यमाणः वर्णः स्वरः इति पाणिनिः लिखित्वा स्थापितवान् तस्य अर्थः कः आ इति स्वतन्त्रतया आगच्छति इति प्रथमपदः अनन्तरं क ख ग ख ङ अनन्तरम् इ च छ ज छ ञ अनन्तरम् उ इतः आगच्छति अनन्तरम् अन्यत् ट ठ ड ठ ण मूर्ध अनन्तरं दन्त त थ द थ न अनन्तरं प प ब फ म समाप्तं मनुष्यस्य वैखरी समाप्ता मातः अनन्तरम् आतः पूर्वं मनुष्यः उच्चारणं कर्तुं न शक्नोति किन्तु मातः अनन्तरं शब्दः नास्ति वा अस्ति बहवः शब्दाः सन्ति यदा तण्डर् भवति यदा मेघघोषः भवति
अथवा यदा मयूरः गायति अथवा कोकिलः गायति मयूरस्य शब्दः भवति, सिंहस्य गर्जनं भवति। संस्कृते एकैकस्य शब्दः एकैकं वदति। कोकिलः कूजति, सिंहः गर्जति किल, शिशुः रुदति, एवं भिन्नभिन्नशब्दाः सन्ति। ये सर्वशब्दान् वयम् उत्पादयितुं न शक्नुमः। कारणं किम्? अस्माकं वैखरी नास्ति सा। शब्दशास्त्रे वदति तां वैखरीं भवान् उत्पादयितुं शक्नोति चेत् भवान् तद् वस्तु स्रष्टुं शक्नोति। भवान् मयूरस्य शब्दस्य उच्चारणं भवान् कर्तुं शक्नोति चेत् भवता किं कर्तुं शक्यते? भवता मयूरस्य सृष्टिं कर्तुं शक्यते। तस्मादेव मेघघोषः इति एकः रागः अस्ति किल, मेघवर्षिणी अमृतवर्षिणी इति वदति। अमृतवर्षिणी रागे एकगीतस्य विस्तारं करोति, गायति चेत् किं भवति? वृष्टिः भवति। तादृशं गायन्ति, वृष्टिं कारयन्ति इति जनाः अद्यापि सन्ति। अथवा रम् इति अग्निबीजस्य यः साधकः अस्ति सः रम् इति अग्निबीजम् एकवारं रम् इति उच्चारणं करोति, यथार्थरूपेण एकवारं सः उच्चारणं करोति, तत्र अग्निः भवति। वयं पूर्वं श्रुतवन्तः तान्सन् कदा वयं श्रुतवन्तः? सः वर्तिकासु यदा दीपं स्थापयति, अक्बर् काले एव आसीत्, अक्बर् सदसि सः तान्सन् गायकः आसीत्, मुख्यगायकः। तस्य चरित्रे वदति, तस्य हिस्टरी मध्ये वदति, तस्य इतिहासे वदति, सः दीपे वर्तिकां स्थापयित्वा सः अग्निबीजस्य विस्तारं यदा करोति तदानीं किं भवति स्म? वर्तिकायाम् अग्निः आगच्छति स्वयमेव, तत् स्रष्टुं शक्नोति। शब्दद्वारा एव सृष्टिः भवति। शब्दः प्रकाशः द्वयोः सान्निध्येन एव सृष्टिः भवति। इदानीं तस्य विस्तारार्थम् अत्र अस्माकं समयः नास्ति, नो चेत् वेदे पर्जन्यसूक्तम् इति एकमस्ति। पर्जन्यसूक्ते अतिस्पष्टरीत्या तद् वदति। यदा शब्दः भवति मेघकोशः, यदा तडित् भवति तदानीम् अस्मिन् प्रपञ्चे, तस्मिन् प्रकाशे, तस्मिन् शब्दे बहूनि नूतनानि वस्तूनि उत्पन्नानि भवन्ति। तदेव सृष्टिप्रक्रिया अस्ति, सा एव सृष्टिप्रक्रिया। अत्र वदति वैखरी इत्युक्ते तस्य तादृशी शक्तिः अस्ति। मनुष्यस्य वैखरी अस्ति, तस्यापि शक्तिः अस्ति। तस्मात् मनुष्यस्य समीपं सः वदति, भवान् वैखरी यदा बहिः प्रेषयति बहु चिन्तया प्रेषयतु, बहु विचिन्त्य भवान् वदतु। कारणं किम्? भवान् कस्य शब्दस्य उत्पादनं करोति, तस्य शब्दस्य समापनं लोके अन्यत्र कुत्रापि न भवति। तत् कुत्र शमति? भवती एव आगच्छति पुनः। तदेव सैकल् अस्ति। भवान् एकस्य शब्दस्य उच्चारणं करोति चेत् सः शब्दः अत्रैव भवति। वयम् अद्य सैन्स् द्वारा अपि तत् प्रूव् कर्तुं शक्नुमः, प्रपञ्चे एव भवति। तत् सा वैखरी पुनः अपि किं करोति? वायुमध्ये गच्छति, अग्निमध्ये गच्छति, अनन्तरं किं वदामि, वायोरग्निः, ततः पृथिवी गच्छति, ततः अन्नं गच्छति, अन्नं गत्वा तदा जलं गच्छति, जलात् पृथिवी आगच्छति, अथवा जलात् अन्नम् आगच्छति, अन्नात् भवती आगच्छति पुनः। अस्मिन् प्रपञ्चे भवता त्यक्त सर्वविधवैखरी भवतः अन्तरङ्गे एव तस्य समापनं भवति। तस्मादेव भगवान् वदति, यदा दुर्मुखः न भवतु। भवान् असुरः अस्ति, दुर्मुखः अस्ति, एकम् असमीचीनं पदम् अन्यया भावनया सृष्टं पदं भवान् बहिः निष्कासयति चेत्, भवतः मुखात् बहिरागच्छति चेत् तस्य समापनं कुत्र? भवतः जीवने एव। भवतः जीवनस्य एव नाशं करोति तत्। तदेव तत्र वदति दुर्मुख। तादृशदुर्मुखस्य किं करोति भगवती?
भवति भगवती अस्ति चेत् भवति ईश्वरचैतन्यमस्ति चेत् भवतः अन्तरङ्गे तस्य अमर्षणं करोतु उत्पन्नम् इति चिन्तयतु कोपः आगतः अहं दृष्टवान् मयि सः शब्दः उत्पन्नः किन्तु परा भवतु पश्यन्ती भवतु मध्यमा भवतु तावत् पर्यन्तं तद् भवतः हस्ते एव अस्ति यदा भवान् तद् बहिः त्यजति यदा वैखरी भवति तदनन्तरं तस्य नियन्त्रणं भवतः हस्ते नास्ति तद् बहिः गतमेव पुनः तस्य विषये भवान् किमपि कर्तुं न शक्नोति तदा एव कृतकर्म इति वदति कर्म सिद्धान्तं तदेव कर्म भवति एव आगत्य तस्य समापनमस्ति तस्मात् दुर्मुखः इति न भवतु अनन्तरं दुर्मुखमर्षिणि हर्षरते सा कीदृशी अस्ति यत्र यत्र आनन्दः अस्ति तत्र एकः असुरगुणः उक्तः अनन्तरं वदति देवगुणः यत्र हर्षः अस्ति यत्र आनन्दः अस्ति तत्र सा रतिम् अनुभवति अस्माभिः कुत्र भवितव्यम् अस्माभिः चिन्तनीयं यत्र दुर्मुखाः सन्ति तत्र वासः न करणीयः स्वयं दुर्मुखेन न भवितव्यम् स्वयं दुर्मुखः भवति चेत् सः यत्र कुत्रापि गत्वा वासं करोति चेदपि प्रयोजनं नास्ति किन्तु स्वयं सः दुर्मुखेन न भवितव्यम् इति साधनां करोति चेत् तर्हि किं करणीयं दुर्मुखैः सह न भवितव्यम् दुर्मुखैः सह भवति चेत् अग्रिमासुराणां नाम वदति मधुकैटभादि तद् कर्णद्वारा एव आगच्छति तत्र वयं तस्मिन् विषये चिन्तयामः तादृशः भवति तस्य कः अर्थः दुर्मुखः न भवतु असमीचीनपदानाम् उपयोगः न करणीयः जीवने अन्येषां भत्सनम् अन्येषां द्वेषणं भत्सनम् इत्युक्ते अन्येन तर्जयति अन्येषां द्वेषणम् अन्येषां निन्दनं केनापि कारणेन अस्माभिः न करणीयम् अस्माकम् अन्तरङ्गे एव न भवेत् अन्तरङ्गे प्रथमं सर्वं भवति चेदपि अस्माभिः किं करणीयं तस्य नियन्त्रणं करणीयं मर्षणं करणीयम् अमर्षणं करणीयं कुत्र कण्ठात् पूर्वम् अस्माकं परा पश्यन्ति मध्यममध्ये तत्रैव तिष्ठतु बहिः न गच्छेत् दशवारं तद् न गच्छति इति चिन्तयतु अनन्तरं तस्य उद्भवः न भवति तदेव तस्य वैशिष्ट्यमस्ति तदेव वदति दुर्मुखमर्षिणि अनन्तरम् अस्माभिः कुत्र भवितव्यं हर्षरते यत्र आनन्दः अस्ति यत्र सन्तोषः अस्ति यत्र जनाः सन्तुष्टाः सन्ति तादृशस्थाने अस्माभिः वासः करणीयः कारणं किं तत्र भगवती अस्ति तत्र ईश्वरीय चैतन्यम् अस्ति अनन्तरं किं वदति त्रिभुवनपोषिणी त्रिभुवनस्यापि पोषणं करोति सा एतत् सर्वमपि वयं बहिः अपि द्रष्टुं शक्नुमः अन्तरङ्गे अपि द्रष्टुं शक्नुमः अहं पूर्वम् उक्तवान् सप्तलोकाः इति भूलोकं भुवर्लोकं स्वर्लोकम् इति भुवनत्रयमत्र एतत् साक्षात् वदति भूः भुवः स्वः महः तपः सत्यम् एतत् सप्तलोकम् अस्माकम् अन्तरङ्गे एव अस्माकम् अन्तरङ्गे सप्तस्थानानि सन्ति अस्माकं षड् चक्राणि सहस्रारपद्मम् एतत् मिलित्वा अस्माकम् अन्तरङ्गे अपि एतानि स्थानानि सन्ति एकैकलोकः सत्यलोकः एवमेव यः आसुरिकप्रवृत्तिं करोति तस्य अन्तरङ्गे एतत् अतलं वितलं सुतलं तलातलं पातालम् इति अधः गच्छति एतत् सर्वम् एतत् सर्वं लोकस्यापि त्रिभुवनस्य अपि नायिका का अस्ति भगवती अस्ति अथवा अस्मासु त्रिगुणाः भवन्ति किल त्रिभुवनम् इत्युक्ते त्रिस्थानस्य त्रिगुणं सत्त्वरज स्तमोगुणम् एतत् त्रिषु स्थानेषु अपि भगवती अस्ति तस्मात् तस्य नायिका अस्ति सा त्रिभुवनपोषिणी वयं तस्याः आवासम् अस्माकम् अन्तरङ्गे कारयामः चेत् अस्माकं पोषणं भवति इत्यर्थः अनन्तरं शङ्करतोषिणी पश्यतु अत्र कवि बहूनि कार्याणि चिन्तयति सर्वम् इदानीं विस्तारं कर्तुं वयं न शक्नुमः शङ्करस्य आनन्दं जनयति सा इत्युक्ते कः अर्थः शिवस्य सन्तोषं ददाति सा यः कोऽपि यस्य कस्यापि कृते यत्किमपि ददाति चेत् यः ददाति सः उपरि एव अस्ति खलु अतः भगवती शिवस्य आनन्दं दातुं शक्नोति चेत् भगवत्याः स्थानं कुत्र
शिवस्य अपेक्षया अपि उपरि अस्ति, अग्रे अस्ति। तदेव तद् सौन्दर्यलहरी मध्ये वदति किल, सौन्दर्यलहरी मध्ये अस्ति किं प्रथमश्लोके एव अस्ति, शिवशक्त्या युक्तो यदि भवति शक्तः प्रभवितुं न चेदेवं देवो न खलु कुशलः स्पन्दितुमपि। देवी शक्ति नास्ति चेत् शिवशक्तिः स्पन्दनमपि कर्तुं न शक्नोति। एतत् अस्माकं जीवनस्य विषये वदति। अस्माकम् अन्तरङ्गे चैतन्यम् अस्ति, तद् पुरुषचैतन्यम् इति यदस्ति, सर्वजडे अपि तत् चैतन्यमस्ति। इदानीं वयं वदामः वृक्षेषु जीवः अस्ति इति, किन्तु शिलाखण्डे अपि जीवः अस्ति इत्येव भारतीयसिद्धान्तः अस्ति। शिलाखण्डस्य अपि जीवः अस्ति, पर्वतस्य अपि जीवः अस्ति, वृक्षस्य अपि जीवः अस्ति, आकाशस्य अपि जीवः अस्ति, सर्वत्र चैतन्यमस्ति। किन्तु तत्र कः भेदः? तत्र विद्यमानचैतन्यं यस्मिन् समये शक्ति तत्र शक्तेः संयोगः तत्र भवति, तदानीमेव क्रियाशक्तिः भवति। तदानीमेव तत् चलति, तदानीमेव चलितुं शक्नोति किल, तदानीमेव लास्यं भवति, तदानीमेव नृत्यं भवति। तदेव तत्रत्य भेदः अस्ति। इदानीं तत्र किं वदति, शङ्करस्य तोषिणी इत्युक्ते तत्र कवि भिन्नभिन्नकार्यम् इत्युक्ते तन्त्रशास्त्रस्य विषये अत्र उल्लेखनं करोति। बहुत्र सन्ति एतत् श्लोके, एतस्मिन् श्लोके शङ्करः अथवा शङ्कराचार्यस्य गुरुः गौडपादः सर्वेपि तान्त्रिकाः, सर्वेषामपि शङ्करस्य सौन्दर्यलहरी, शङ्कराचार्येण लिखितं सौन्दर्यलहरीं पूर्णं तदेव तन्त्रशास्त्रविषये समग्रश्रीविद्यामन्दिरस्य एतद् वदति। तत्र तस्य क्रियाः वदन्ति, कथं करणीयं, भगवत्याः वर्णनं सर्वमपि अस्ति। समानं गौडपादाचार्येण लिखितम् एकतान्त्रिकग्रन्थम्। एतैः सर्वैः तत् कृतमस्ति। तदेव वदति तादृशी अस्ति सा, शङ्करस्यापि तोषणं करोति इत्युक्ते शिवस्य अपेक्षयापि उपरि स्थाने अस्ति तस्याः। अनन्तरं किल्बिषमोषिणी, यत् अस्मासु कलङ्कमस्ति तस्य सा चौर्यं करोति इत्युक्ते कः अर्थः? यः ईश्वरसमर्पणं करोति तस्य अन्तरङ्गे न्यूनताः सन्ति चेत्, कलङ्कमस्ति चेत्, मालिन्यमस्ति चेत् भगवती किं करोति? तत् स्वयमेव सा तत् स्वीकृत्य गच्छति। स्वीकरोतु स्वीकरोतु इति वक्तव्यं नास्ति, मोषणं करोति सततः, तत् तया स्वयमेव सा स्वीकरोति, भक्तं पृष्ट्वा न स्वीकरोति। भक्तः भवति चेत् पर्याप्तम्, अन्यत् किमपि करणीयं नास्ति। भक्तस्य अन्तरङ्गे विद्यमान मालिन्यं सा स्वयमेव स्वीकरोति। किल्बिषमोषिणी घोषरते, तत्र पूर्वं यदुक्तं हर्षरते, अत्र वदति घोषरते। घोषरते इत्युक्ते कः अर्थः? यत्र यत्र वेदघोषः वदति, वेदशब्दः, वेदमित्युक्ते विज्ञानं, ज्ञानम्, अस्माकं वेदसूक्तं, यत्र यत्र वेदसूक्तस्य चाण्टिङ्ग् भवति तत्र भगवती सान्निध्यं भवति इति वदति कवि। यत्र यत्र वेदोच्चारणं भवति, यत्र यत्र ज्ञानविषये चर्चा भवति, यत्र यत्र ज्ञानमस्ति तत्र घोषे कस्याः रतिः अस्ति? भगवत्याः रतिः अस्ति। यत्र आनन्दः अस्ति, यत्र ज्ञानमस्ति, स्थानद्वये अपि का अस्ति? भगवती अस्ति। अनन्तरपङ्क्ति किमस्ति? धनुजनिरोषिणी इत्युक्ते दानवानाम् असुराणां नाशं करोति। दिदिसुतशोषिणी, दिदिसुत रोषिणी, तेन सह क्रोधं करोति, तस्य उपरि क्रोधं करोति। कस्य? दानवस्य, दैत्यस्य। द्वौ अपि असुरस्वभावस्य द्विमुखम्। इदानीं समयः तु जातः, तद् किम् इति वयम् अनन्तरं तस्य विवरणं पश्यामः। द्विविध असुराः, तत् द्विविधदुर्गुणाः, द्विविधचिन्तनम्, एतद्वयमपि अन्तरङ्गे, तदेव तस्य वैशिष्ट्यं। तस्य द्वयोः अपि दुर्गुणयोः सा किं करोति? नाशं करोति, निरोधं करोति। एवं दुर्मदशोषिणी। अनन्तरं यस्य दुर्मदः अस्ति, मदः इत्युक्ते अहङ्कारः, मदः इति वदति किल, मदं सम्यक् अपि भवति, अभिमानः अपि भवति, किन्तु अभिमानः अहङ्कारः भवति चेत् किं भवति?
दुर्मदः यत्र यत्र दुर्मदः अस्ति तस्य किं करोति भगवती तदपि नाशयति तादृशी अस्ति सा सिन्धुसुते एकं लक्ष्मीदेवी इति एकः अर्थम् अहं पूर्वम् उक्तवान् सिन्धु इत्युक्ते अस्माकं सहस्रारपद्मे सिन्धु बैन्दवस्थानम् इति वदति यदा ललितासहस्रनामं स्वीकृत्य पठामः तत्र वयम् एतत् द्रष्टुं शक्नुमः भगवत्याः स्थानं कुत्र वदति तत् सिन्धु अस्माकम् अन्तरङ्गे विद्यमान बिन्दुस्थाने अस्माकम् अन्तरङ्गे विद्यमान सिन्धुस्थाने अस्माकम् अन्तरङ्गे विद्यमान बैन्दवस्थाने या भगवती अस्ति सा अस्माकं रक्षणं करोतु दुर्मदशोषिणी सिन्धुसुते तत्र तस्य पुत्री अस्ति सा तत्रैव सा जन्म प्राप्नोति सा कीदृशी अस्ति जय जय सा जयं प्राप्नोतु जय जय हे महिषासुरमर्दिनी रम्यकपर्दिनी शैलसुते हे महिषासुरमर्दिनी मम अन्तरङ्गे विद्यमान महिषासुरस्य मर्दनं करोतु मम अन्तरङ्गे विद्यमान माहिषचिन्तनस्य आसुरिकचिन्तनस्य यानि यानि चिन्तनानि मम अन्तरङ्गतः आसुरिकचिन्तनानि महिषा इव बुद्धिं विना बोधं विना यदा बहिरागच्छति तस्य मर्दनं करोतु कथं जय जय जयारवेण का करोति रम्यकपर्दिनी शैलसुते हे शैलसुते हे पर्वतपुत्री रम्यकपर्दिनी अत्यन्तसुन्दर वेणीयुक्त अत्यन्तसुन्दरजटायुक्त अतिसुन्दरजटायुक्त भगवती पर्वतपुत्री का सा पार्वती इत्युक्ते भूमि इति वयं पश्यामः चेत् अत्यन्तसुन्दरपर्वतः पर्वते सर्वत्र वनं तादृशी भूमिदेवी तादृश एतत् प्रपञ्चमेव समष्टिरूपेण यदा वयं देवी इति पश्यामः सा देवी अथवा मम अन्तरङ्गे विद्यमान मम शुभचिन्तनानि मम महिषासुरस्य मम अन्तरङ्गतः भिन्नभिन्नरूपेण बहिरागच्छन्ति कीदृशरूपेण अत्र भिन्नभिन्नं दुर्मुख दुर्धर अनन्तरं भिन्नभिन्न असुररूपेण दुर्मद तादृश भिन्नभिन्नरूपेण मम अन्तरङ्गात् ये असुराः बहिरागच्छन्ति तादृश सर्वविध आसुरिकचिन्तनस्य दमनं करोतु भगवती अनन्तरं मयि भगवती आवासं करोतु जय जय मम अन्तरङ्गे तादृश भगवत्याः जयः भवतु इति तस्य सामान्य अर्थः वयम् एकवारम् उक्त्वा समापयामः सुरवरवर्षिणि दुर्धरधर्षिणि दुर्मुखमर्षिणि हर्षरते त्रिभुवनपोषिणि शङ्करतोषिणि किल्बिषमोषिणि घोषरते धनुजनिरोषिणि दिदिसुतरोषिणि दुर्मदशोषिणि सिन्धुसुते जय जय हे महिषासुरमर्दिनि रम्यकपर्दिनि शैलसुते